प्रारम्भं वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम श्री गुरुभ्यो नमः। रुक्मिणी महोदय भवती सरस्वती श्लोकमपि वदति वा? भवान् शारदा श्लोकम् उक्तवान्। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामः सिद्धस् भवतु अस्माकं सदा। The chandas is not right. नमस्ते मधुमती महोदय, धन्यवादाः। विभूति महोदय, रुक्मिणी महोदय, धन्यवाद। नमस्ते महोदय। This Sharadam Bhoja Sringeri Matha, it is composed by Sringeri Matha. आम् सत्यम्। किमपि संशयः अस्ति वा? गतसप्ताहे वयं किं पठितवन्तः? किमपि संशयः अस्ति वा? निच् प्रत्यय न एकं सूत्रं वयं दृष्टवन्तः किल? तत्र किमपि संशयः अस्ति वा? किं सूत्रं वयं दृष्टवन्तः गतसप्ताहे? प्रातिपदिकान्त नुम् विभक्तिषु च। तत्र किमपि संशयः अस्ति वा? प्रातिपदिकान्त नकारः, अत्र विषयत्रयमस्ति तस्मिन् सूत्रे। प्रातिपदिकस्य अन्ते नकारः भवति चेत् किं रूपं सिद्ध्यति, कुत्र णत्वं भवति? एतत् सूत्रं समासस्य विषये वा न वा? समासस्य विषये नास्ति वा? किमर्थम्? तत्र न तु समासः, प्रातिपदिकेन प्रत्ययं समस्यते। But is that a samasam? No, it's not a samasa. No, this sutram is samasa sutram va na va? Etat sutram kasmin विषये एतत् सूत्रम् अस्ति? प्रातिपदिकान्त नकारः, तत्र माशवापिन् इति शब्दः समासपदमेव। माश इति एकं पदम् अस्ति। अस्तु अत्र द्वयं मिलित्वा एव माशवापिन् इति भवति। अस्तु। सामान्यतया समासे णत्वं न भवति, किन्तु तत्र यथा अपवादः सर्वदा भवति एव। समासे न भवति णत्वं, किन्तु केचन केषुचित् सूत्रेषु णत्वं भवति समासे अपि। एतत् सूत्रं समासस्य विषये एव। तत्र माशवापिन् इति शब्दः एक समस्त पदम्, ऐ मीन् प्रातिपदिकम् ऑफ समास। अतः तत्र णत्वं भवति। प्रातिपदिकस्य अन्ते नकारः अस्ति चेत् तत्र णत्वं भवति।
अतः माशवापिन् किन्तु तत्र विकल्पेन भवति मुख्यः विषयः विकल्पेन भवति णत्वम् अतः रूपद्वयं भवति माशवापिनौ माशवापिणौ द्वयमपि साध्यं रूपद्वयमस्ति नुं सम्बन्ध नकारः इत्युक्ते केवलं नपुंसकलिङ्गे प्रथमा विभक्ति द्वितीया विभक्ति बहुवचने तत्र नत्वं कथं भवति इत्युक्ते एतस्य सूत्रस्य कारणेन एव नुं सम्बन्ध नकारः प्रातिपदिकान्त नुं विभक्तिषु च इति सूत्रेण नपुंसकलिङ्गे प्रथमा द्वितीया बहुवचने नत्वं भवति अकारान्त शब्दः नपुंसकलिङ्गे यथा फल इति अकारान्त शब्दः तादृश माशवाप इत्यपि एकः अकारान्त नपुंसकलिङ्ग शब्दः तत्र प्रथमा विभक्ति बहुवचने द्वितीया विभक्ति बहुवचने णत्वं भवति तदनन्तरं विभक्ति सम्बन्धी नकारः कुत्र कुत्र विभक्तिषु विभक्ति सम्बन्धी नकारः इत्यनेन णत्वं भवति केषुचित् विभक्तिषु भवति विभक्तिषु केषु विभक्तिषु भवति कोऽपि वदति वा केषु विभक्तिषु णत्वं भवति विभक्तिसम्बन्धी नकारः इति अस्ति तृतीया विभक्तिः तृतीया षष्ठी बहुवचन अपि भवति तदैव तावदेव तृतीया एकवचने षष्ठी बहुवचने पुल्लिङ्गे नपुंसकलिङ्गे तृतीया एकवचने षष्ठी बहुवचने भवति तदनन्तरं स्त्रीलिङ्गे केवलं षष्ठी बहुवचने भवति किमपि संशयः अस्ति वा अभ्यासं कुर्मः वा आं महोदय अस्तु एकनिमिषं तस्मात् पूर्वम् एकमपि सूत्रमस्ति तदपि दृष्ट्वा वयम् अभ्यासं कुर्मः अस्तु चैत्रा महोदय कुमति च इति एकं सूत्रम् अस्ति पठति वा कोऽपि अहं पठामि महोदय अस्तु पठतु कुमति च यदि पूर्वपदे निमित्तवर्णः वर्तते उत्तरपदे कुत्रापि ख वर्गवर्णयुक्तं वर्तते च तर्हि णत्वं नित्यं भवति कवर्ग पठतु कवर्गवति उत्तरपदे प्रातिपदिकान्त नुं विभक्तिषु नित्यं णत्वं स्यात् सो उदाहरणः दौर् अधिकं भाग्येन दौर्भाग्येण इति णत्वम् अस्ति तत्र दौर्भाग्येन इत्यस्य उत्तरपदे गकारः दट् इस् कवर्गीयः अस्ति अतः णत्वं नित्यम् अत्र न तु वैकल्पिकः सो वर्षभाग्येन चक्रवाकेण अपि तथा वर्षभोग्येन भोग्येन चक्रवाकेण तथा पूर्वसूत्रे वयं दृष्टवन्तः वैकल्पिकः भवति णत्वम् इति अतः रूपद्वयं भवति किन्तु एतेन सूत्रेण णत्वं नित्यं भवति अतः एकमेव रूपं तत्र रूपद्वयं नास्ति
किमर्थं चेत् एतत् सूत्रं पूर्वस्य सूत्रस्य अपवादः इति न वक्तुं शक्नुमः, किन्तु विधिसूत्रम् इत्युक्ते पूर्वसूत्रे वयं किं दृष्टवन्तः, अत्र पूर्वपदे निमित्तवर्णः अस्ति वा इति द्रष्टव्यम् आदौ, तदनन्तरम् उत्तरपदे नत्वकार्यं भवति, मध्ये अव्यवधायकवर्णाः इत्यपि द्रष्टव्यम्, सर्वे अपि अव्यवधायकवर्णाः सन्ति चेत् तत्र नत्वं भवति विकल्पेन इति। किन्तु एतस्मिन् सूत्रे कुमति च इति अस्ति। कु इत्युक्ते कावर्गीयवर्णः, किमपि कावर्गीयवर्णः अत्र उत्तरपदे अस्ति चेत् तत्र नत्वं नित्यं भवति। अतः पूर्वसूत्रे विकल्पेन भवति नत्वं, किन्तु एतेन सूत्रेण नत्वं नित्यं भवति, तत्र एव भेदः। अतः उत्तरपदे सर्वदा पश्यन्तु तत्र किमपि कावर्गीयवर्णः अस्ति वा इति। अस्ति चेत् तत्र विकल्पेन नत्वं न भवति, किन्तु नित्यं नत्वं भवति, एकमेव रूपम्। अत्र पूर्वपदे निमित्तवर्णः वर्तते, पूर्वपदं तत्र दौर् इति पूर्वपदं, तत्र निमित्तवर्णः रेपः अस्ति। उत्तरपदे कुत्रापि कावर्गवर्णयुक्तं वर्तते च तर्हि नत्वं नित्यं भवति। अत्र उत्तरपदे कुत्रापि कावर्गीयवर्णः अस्ति वा इति पश्यन्तु, तत्र अस्ति भाग्येण, तत्र गकारः अस्ति कावर्गीयवर्णः, अतः तत्र नत्वं नित्यं भवति। अत्र किमपि कावर्गीयवर्णः नास्ति चेत् नत्वं विकल्पेन भवति, किमपि कावर्गीयवर्णः अस्ति चेदेव नत्वं नित्यं भवति। अतः एव वर्षभोग्येण, तत्रापि वर्ष इति पूर्वपदं, भोग्येण इति उत्तरपदं, तत्र आदौ वयं द्रष्टव्यं निमित्तवर्णः अस्ति वा पूर्वपदे इति। अत्र रेपः अस्ति, तदनन्तरं मध्ये अपि सर्वे अपि अव्यवधायकवर्णाः सन्ति वा इति पश्यन्तु, मध्ये अपि बकारः अस्ति, ओकारः अस्ति, सर्वे अपि अव्यवधायकवर्णाः। अत्र गकारः अस्ति, अतः नत्वं नित्यं भवति। तत्र यकारः सर्वे अपि, अत्र रेपः अस्ति, तदनन्तरं मध्ये ये वर्णाः सन्ति, बकारः, ओकारः, गकारः, यकारः, एकारः, सर्वे अपि अव्यवधायकवर्णाः एव, अतः तत्र नत्वं भवति। किन्तु विकल्पेन वा नित्यं वा इति वयं कथं निर्णयं करणीयम् इत्युक्ते तत्र कावर्गीयवर्णः किमपि अस्ति वा इति पश्यन्तु। तत्र कावर्गीयवर्णः अस्ति चेत् नित्यं भवति नत्वम्, अतः एकमेव रूपं भवति। तादृशमेव चक्रवाक्येण अपि। कोऽपि वक्तुं शक्नोति वा? अत्र पूर्वपदं किम्? चक्र। चक्र। उत्तरपदं? वाक्येन, वाक्येन, वाच् वाक्येन। तत्र ककारः अस्ति, सो चक्र, तत्र निमित्तवर्णः कः? ऋकारः, रकारः, रेपः, रेपः, रेपः। मध्ये के वर्णाः सन्ति? अकारः, वकारः, अगेन one more आकारः, and then ककारः, एकारः। सर्वे अपि के वर्णाः? अव्यवधायकवर्णाः। तत्र उत्तरपदे कावर्गीयवर्णः अस्ति वा? क वर्णः अस्ति, ततः नकारस्य णत्वं भवति।
अतः एकमेव रूपं चक्रवाकेण। किमपि संशयः अस्ति वा? अतः अत्र किमपि विभक्तिरूपम् अस्ति चेत् तत्र विषयत्रयं द्रष्टव्यम्। अत्र आदौ निमित्तवर्णः अस्ति वा पूर्वपदे, उत्तरपदे कः वर्णः अस्ति, किमपि कावर्गीयवर्णः अस्ति वा। तस्मात् पूर्वं मध्ये ये वर्णाः सन्ति ते सर्वे अपि अव्यवधायकवर्णाः सन्ति वा इति पश्यन्तु। तदनन्तरम् उत्तरपदे किमपि कावर्गीयवर्णः अस्ति वा इति पश्यन्तु। तदनन्तरं नत्वं विकल्पेन भवति वा नो चेत् नित्यं भवति वा इति स्पष्टं भवति। तदनन्तरं लेखनीयम्। अतः अत्र सोपानानि कथं भवति? वर्षभोग्येन, आदौ रसाभ्यां नो नः, तावदेव। समानपदे त्यजतु। किमर्थं चेत् अत्र समस्तपदम् इति कारणेन सम्पूर्णसूत्रं वयं न प्रयोगं कर्तुं शक्नुमः तत्र। अतः केवलं रसाभ्यां नो नः। तदनन्तरम् अट्कुप् वाङ्नुं व्यवायेति। तदनन्तरं प्रातिपदिकान्त नुं विभक्तिषु च। तदनन्तरं कुमति च। तादृशं सोपानानि भवन्ति। वयम् अभ्यासं कुर्मः। विभूति महोदय, तदनन्तरं रुक्मिणी महोदये, मधुमती महोदये। क्षम्यताम्। कार्यवाहिनी पूर्वपद कार्य, उत्तरपद वाहिनी। सम्यक्। निमित्तवर्ण रेफ् अस्ति। मध्ये वकार, आकार, हकार, ईकार अस्ति। अत्र कवर्गीयवर्ण नास्ति। सम्यक्। अतः रूपद्वयं वा एकमेव रूपं वा? कावर्गीय अस्ति चेत् एकमेव रूपं भवति। कावर्गे नास्ति, अतः णा न भवति। रूपद्वयं भवति किल? रूपद्वयम् इत्युक्ते किं? नत्वं भवति एकस्मिन् रूपे, नत्वं न भवति एकस्मिन् रूपे। अतः कार्यवाहिनी अपि सम्यक्, कार्यवाहिनी अपि सम्यक्। अवगच्छति वा? इदानीं वदतु, अत्र प्रातिपदिकान्तः नकारः इत्यनेन तत्र णत्वं विकल्पेन भवति वा, नो चेत् नुं सम्बन्ध नकारस्य कारणेन वा, नो चेत् विभक्ति सम्बन्धी नकारस्य कारणेन वा? पदं किम् आसीत्? कार्य वाहिनी। कार्यवाहिनी। वदतु। So out of these three, because of one it happens. First one, Pratipadikanta.
प्रातिपदिकान्तनकारः वा कार्यवाहिनी कार्यवाहिनी इति अस्ति Mahodaya, so is it because of the third one that the Strilingam? वदतु महोदय Can you go back to that page? That's great. एकनिमिषम् Karyavahin, so the Antima Padam is in and Strilingam. Ataha Karyavahini iti aham chintayami. सो प्रातिपदिकान्तनकारः वा नुम् सम्बन्धनकारः वा नो चेत् विभक्तिसम्बन्धी नकारः वा But Strilingam comes only in the Strilingam. third one. That comes only in the third one. But I'm just thinking, where is that Vibhakti Sambandham there? विभक्तिसम्बन्धी Karyavahin. स्त्रीलिङ्गम् इति भवती वदति चेत् प्रातिपदिकान्तनकारः एव भवति तत्र प्रातिपदिकान्ते एव तत्र कार्यवाहिनी इति भवति यथा नदी शब्दवत् नदी इति प्रातिपदिकं भवति तत्र किल तादृशं कार्यवाहिनी इति अस्ति चेत् तत्र स्त्रीलिङ्गम् इति वयं चिन्तयामः चेत् प्रातिपदिकान्तनकारः एव भवति किन्तु तत्र प्रश्नः कार्यवाहिनी इति पदं स्त्रीलिङ्गशब्दः वा इति It's a trick question. Karyavahin. So गुणिन् शब्दवत् खलु भगिनि नकार Karyavahin. कार्यवाहिनी स्त्रीलिङ्गशब्दं वा maybe like Gunin Shabda, when it becomes. There is a possibility of it being Strilinga also, but I'm just trying to confuse you. There is a possibility, but I'm just trying to confuse you, that's all. Strilinge samana rupameva. Strilinge samanam rupam. Yeah, so it could be possibly, सम्बन्धात् एव वयं वक्तुं शक्नुमः. Even then, we won't be able to say that unless you have a really big sentence. Okay, naman shabda, nakaranta napumsakalinga shabda. Rupam kim bhavati? Pratama vibhakti rupani. What sabda? I'm sorry. Naman. Namani, namani. Naman? Namani, namani. Namani, namani. Yeah, namani. For dvivachana, dirgha ikara? Namani, namani. For dvivachana. No, namani, namani. Namani. Oh, okay. Dirgha ikara. Oh, okay. Dirgha
इकार द्विवचने किं भवति तत्र Okay, दीर्घ इकार. Okay. कर्मन् शब्दः अपि तादृशमेव नकारान्त नपुंसकलिङ्गशब्दः कर्म कर्मणि कर्माणि तत् यद् कर्मणि तत्र नकारं भवति. तत्र नकारः अस्ति नत्वं भवति न न न अत्र नकारः अस्ति तादृशम् अहं तत्र किम् ईकार दीर्घस्य विषये भवती उक्तवती. ओके. प्रातिपदिकान्त नकारः भवती उक्तवती किल महोदये मधुमती महोदये आं महोदय भवती उक्तवती किल स्त्रीलिङ्गशब्दः एव एतत् अवगच्छति वा भेदः वयं कथम् अवगन्तुं शक्नुमः नपुंसकलिङ्गशब्दः वा नो चेत् एतद् पदं स्त्रीलिङ्गशब्दः वा इति वयं कथम् अवगन्तुं शक्नुमः You have to know the word. That is only you have to know whether it is a nakarantah shabdah eva va no chet akaranta napunskalinga shabdah iti vayam chintayamah chet tatra brahmah bhavati kila. So karyavahini च स्त्रीलिङ्गशब्दः ईकारान्त स्त्रीलिङ्गशब्दः नदीशब्दवत् रूपाणि भवन्ति अतः प्रथमा विभक्ति एकवचनरूपं कार्यवाहिनी तस्य प्रातिपदिके नकारः अस्ति अतः प्रातिपदिकान्तः नकारः इत्यनेन तत्र नत्वं भवति. So you have to know the word. It ends with what you should know. Otherwise, we might get confused. What is the pullinga rupa? Karyam bhagati iti karyavahini vaha? Karyavahini. If it is vahinah, then it will be like masha vapin shabdavat. Yeah. Masha vapin, masha vapi, masha vapinau, masha vapinah. So it will be karyavahi pullinge. Karyavahi, karyavahinau, karyavahinah, vahinah. So pratama vibhakti ekavachana rupam pullinge vahi iti hrasva ikaranta. hrasva ikara bhavati. Okay. महोदय ये तु तत्पुरुष समासः खलु समासस्य विषये मम ज्ञानम् अल्पज्ञानम् अतः भवती मां सूचयतु किं भवति. न समास नत्वं मध्ये न आगच्छति इति अहं चिन्तयामि. सामान्य नियमः तादृशमेव. सामान्यतया समासे नत्वं न भवति किन्तु तत्र एतेन सूत्रेण समासे अपि नत्वं भवति. किन्तु कुत्र कुत्र भवति इत्युक्ते तत्र विभक्तिरूपेषु भवति. पुल्लिङ्गे द्विवचने अपि भवति. तदनन्तरं स्त्रीलिङ्गे नदीशब्दवत् भवति. तत्र यत्र यत्र नकारस्य अवकाशः अस्ति इति पश्यन्तु तत्र सर्वत्र नकारः भवति एव. तदनन्तरं नपुंसकलिङ्गे प्रथमा विभक्ति द्वितीया विभक्ति बहुवचने भवति. तदनन्तरं तृतीया विभक्ति एकवचने षष्ठी बहुवचने अपि भवति. अतः तत्र प्रातिपदिके एव नकारः अस्ति चेत्
यथा तत्र अस्ति किल कार्यवाहिनी तत्र प्रातिपदिके एव नकारः अस्ति अतः नदी शब्दवत् रूपाणि कथं भवति तत्र कार्यवाहिनी कार्यवाहिन्यौ कार्यवाहिन्याः अतः तत्र नकारः सर्वत्र अत्र भवति किल यथा नद्या कार्यवाहिन्या अतः सर्वत्र एव नकारः तत्र भवति स्त्रीलिङ्गे अवगच्छति वा So tat sarvada natvam also bhavat natvam bhavati bhavati स्त्रीलिङ्ग strilinga स्त्रीलिङ्गे so nakaranta pradipadikam iti karanat sarvatra you see the natvam okay strilinga okay पुल्लिङ्गे अपि तादृशमेव आसीत् किल पुल्लिङ्गे एव वयं दृष्टवन्तः पुल्लिङ्गे अपि तत्र कुत्र कुत्र अवकाशः अस्ति इति पश्यामः चेत् तत्र केवलं पुल्लिङ्गे तत्र पश्यतु पुल्लिङ्गे अत्र द्विवचने अपि भवति बहुवचने अस्ति तदनन्तरं वापि नं द्वितीया विभक्ति तृतीया विभक्ति यत्र यत्र नकारस्य अवकाशः अस्ति तत्र यत्र यत्र भवति तत्र सर्वत्र रूपद्वयं भवति and tatra eva kumati cha iti sutrena if uttarapade kavargiya varnah bhavati chet nityam natu vikalpah न तत्र विकल्पः न नित्यं भवति एकमेव रूपं भवति no that's what I'm saying if so, okay yeah no need for the kumati cha tatra okay अत्र हर्षभावेन इति वयं स्वीकुर्मः चेत् तत्र कावर्गीयवर्णः नास्ति अतः रूपद्वयं भवति no what I'm saying is if there is a kavargiyvarnah asti chet then it will be nityam only ekameva roopam एकमेव रूपं भवति विभूति महोदय भवान् अवगच्छति वा सो कार्यवाहिनी स्त्रीलिङ्गपदं नदी शब्दवत् तस्य रूपाणि भवन्ति if it had been napumsakalinga then we would have had it as karyavaha then you will have only in prathama vibhakti dvivachanam tritiya vibhakti dvivachanam so you have to know the konja shabda paricaya avashyakam tatra no chet bramah bhavati कार्यवाहिनी स्त्रीलिङ्गपदम् अतः प्रातिपदिकान्त नकारः तस्य रूपाणि नदीशब्दवत् भवति रूपद्वयम् अतः कार्यवाहिनी अपि सम्यक् एव कार्यवाहिनी अपि सम्यक् एव so simhavahini or simhavahini tatrapi रूपद्वयम् अस्ति सिंहवाहिनी तत्र no निमित्तवर्णः नास्ति ओके अस्तु इदानीं ओके मया अवसरः अस्ति रवि मयूखेन तत्र निमित्तवर्णः रेपः अस्ति पूर्वपदे वकारः इस् अव्यवधायकवर्णः एव and then उत्तरपदे ककारः अपि भवति so the सोपानानि प्रथमसोपानं निमित्तः वर्णः अस्ति वा इति निमित्तः वर्णः अस्ति समस्तपदं नो अव्यवधायकवर्णाः
एव सन्ति so then खवर्गीयवर्णः अपि अस्ति उत्तरपदे so ततः णत्वं नित्यं भवति अतः नित्यं भवति न तु विकल्पेन आदौ वयं चिन्तयामः विभक्तिसम्बन्धी नकारः तत्र प्रातिपदिकान्ते विभक्तिषु इति सूत्रेण नत्वं विकल्पेन भवति इति किन्तु वयं यदा वयम् उत्तरपदे दृष्टवन्तः तत्र कावर्गीयवर्णः अस्ति अतः विकल्पेन न कुमति च इति सूत्रेण नत्वं नित्यं भवति सम्यक् धन्यवादः मधुमती महोदय वर्षभोग्येन but before I answer I just wanted to recall this avyavadayika varnaha. I forgot. If I can request you to see, I remember like this when I taught in SAFL Samskrita Bharati tatra I told the kids Hawaii cup. Okay, Hawaii, Hakara, Vakara, Yakara. Then cup means Kavargiya, Pavargiya. Like that you can remember. And Hawaii cup. Add to that. So I love listening to the music. I drink coffee, something like that you think. So Hawaii, you are in Hawaii, something like that. So Hawaii cup, Swaraha. So avyavadayika varnaha ityukte vadatu. वर्षभोग्येन निमित्तवर्णः अस्ति पूर्वपदे तत्र ट्रिक् क्वेश्चन् निमित्तवर्णः कः वर्ष तत्र रेपः अपि अस्ति षकारः अपि अस्ति तत्र निमित्तवर्णः कः द्वयमपि निमित्तवर्णः खलु द्वयमपि निमित्तवर्णः but only one you can take. I don't know the rule which has to be taken. So the last nimitta letter. So from shakara. that only had Shakara. भोग्येन वर्ष भोग्येन so अव्यवदायिकवर्णाः नास्ति खलु अव्यवदायिकवर्णाः इत्युक्ते हकारः बकारः न तेन कारणेन नत्वं भवति वा न वा अव्यवदायिकवर्णः अस्ति चेत् नत्वं भवति सत्यम् अत्र अव्यवदायिकवर्णः नास्ति अव्यवदायिकवर्णाः सन्ति इति कारणेन एव नत्वं भवति किल आम् तत्र नकारः अन्ते अस्ति No, Mahodaya, the explanation should be different, right? Avyaiva vadayaka varnaha santi chet natvam na bhavati. That is the iti na. No. Avyaiva vadayaka varnaha santi chet natvasya bhadakam nasti. अव्यवदायक इत्युक्ते नत्वकार्यस्य बाधकं नास्ति व्यवदायक इति अस्ति चेत् नत्वकार्यस्य बाधकम् अस्ति so अव्यवदायकवर्णाः सन्ति चेत् इति कारणेन natvam na bhavati but because if there is a vyavadayaka varna then their protective effect is gone right so
Mahodaya, what was that now? So अव्यवधायकवर्णाः तत्र सन्ति वा? सर्वे वर्णाः अव्यवधायकवर्णाः एव वा? न Mahodaya. Which varna is not avyavadayaka? हकारः नास्ति, वकारः नास्ति, यकारः अपि नास्ति। अत्र पश्यतु, अत्र अव्यवधायकवर्णाः इत्युक्ते ये वर्णाः मध्ये सन्ति। अस्तु, आदौ मध्ये ये वर्णाः सन्ति, तत्र शकारः अस्ति, तत्र अन्ते नकारः अस्ति। नकारः, सो भकारः, मध्ये वर्णाः भकारः, ओकारः, गकारः, यकारः, एकारः सन्ति। ये वर्णाः वदतु, तत्र कुत्र भवति? अत्र अट्कुप् वाङ्गं व्यवायेपि इति सूत्रम् इदानीम् एव अहम् उक्तवती, तत्र हवाय् कप् स्वराः। सो हवाय् इत्युक्ते हकार, वकार, यकार, तत्र किं के वर्णः? यकारः अस्ति। अनन्तरं कप्, तत्र किम् अस्ति? कावर्गीय पावर्गीय वर्णः किम् अस्ति तत्र? कः अस्ति? गा अस्ति, परन्तु गा अस्ति, गा अस्ति। and this according to this kumati cha, that's the next sopanam. So it's according to that it nakaram natvam nityam bhavati. सत्यम्। अतः नत्वं भवति। केन सूत्रेण नत्वं भवति? So please go through the steps again. आदौ निमित्तवर्णः अस्ति वा? आदौ विभागं कुर्वन्तु, पदस्य विभागं कुर्वन्तु। पूर्वभागम् उत्तरभागम् इति आदौ विभागं कुर्वन्तु। अत्र पूर्वभागे निमित्तवर्णः अस्ति वा इति पश्यन्तु। तदनन्तरं मध्ये नत्वं सदा उत्तरपदे एव भवति समासे। अतः मध्ये ये वर्णाः सन्ति ते सर्वे कीदृशवर्णः? अव्यवधायकवर्णः वा व्यवधायकवर्णः वा इति पश्यन्तु। अत्र केवलम् अव्यवधायकवर्णाः सन्ति चेत् नत्वं भवति। किन्तु इदानीं प्रश्नः, तत्र नत्वं नित्यं भवति वा नो चेत् विकल्पेन भवति वा इति। नत्वं नित्यमेव भवति। किमर्थं चेत् तत्र कावर्गीयवर्णः अस्ति उत्तरपदे, अतः कुमति च इति सूत्रेण तत्र नत्वं नित्यं भवति। स्पष्टं वा महोदय? एकः प्रश्नः। एकं सूत्रम् अस्ति, तत्र तृतीयवर्ण गकारः becomes vyavadayaka I forget that sutra. There's one place that the gakaraha becomes Sanyayam magaha. Oh, okay. Sanyayam magaha tatra purvapade antima varnaha kevalam gakaraha. Kavargya varnaha sarve api na. No, just the gakaraha. Just the third letter. Okay. Only ga varnaha tatra purva padasya ante bhavati chet. So samnyayam agaha. Okay, that was I forgot that. Astu. Idanim अहं वदामि। अत्र पूर्वपद हर्ष उत्तरपद भावेन हर्षभावेन पूर्वपदे द्वय निमित्तवर्णं सन्ति। रेफ sh cha. So I will take sha. You will take shala. You have to take only sha. Astu.
मध्ये भकार आकार वकार एकार. So हवाई कप फॉर्मूला प वर्गस्य भ एवं व सन्ति. So अतः णत्वं द्वयवर्ण भ व द्वय नत्वं विकल्पेन भवति वा नित्यं भवति वा? नित्यं भवति. नित्यम् इत्युक्ते एकमेव रूपं भवति वा? तत्र गकारः अस्ति वा उत्तरपदे? न, गकार नास्ति. गकारः नास्ति चेत् विकल्पेनैव भवति नत्वम्. अत्र पश्यतु, वर्षभोग्येण तत्र गकारः अस्ति. अतः नत्वं नित्यं भवति, एकमेव रूपम् अतः. किन्तु अत्र कार्यवाहिनी तत्र गकारः नास्ति उत्तरपदे, अतः नत्वं विकल्पेन भवति, अतः रूपद्वयम्. अत्र हर्षभावेन अपि तादृशम् एव, तत्र गकारः नास्ति उत्तरपदे, अतः रूपद्वयं भवति, अतः विकल्पेन भवति हर्षभावेन हर्षभावेन. द्वयमपि सम्यक् एव. विकल्पेन भवति. केवलं तत्र किमपि कवर्गीयवर्णः तत्र अस्ति चेदेव नत्वं नित्यं भवति. अस्तु, सम्यक्, धन्यवादः. सम्यक्, धन्यवादः. रुक्मिणी महोदय, भवत्याः अवसरः वा? आं महोदय. क्षोभावहानि. क्षोभावहानि तत्र अहं न जानामि पूर्वपदं किम् इति. क्षोभा. ओके. सो निमित्तवर्णः शकारः भवति पूर्वपदे एव. उत्तरपदे नकारः भवति. मध्ये अव्यवधायकवर्णाः एव सन्ति. कुमति च इति सूत्रेण कवर्गीयवर्णाः नास्ति. तस्मात् कारणात् णत्वं विकल्पेन भवति. अस्तु, सम्यक्. बट् अहं विस्मृतवती. अत्र तत्र नुं सम्बन्धी नकारः इति कारणेन तत्र णत्वं विकल्पेन भवति. That sutram is there. प्रातिपदिकान्त नुं विभक्ति इति सूत्रम् अस्ति, किन्तु तत्रापि भागत्रयम् अस्ति. केन भागेन तत्र भवति इत्युक्ते नुं सम्बन्धी नकारः इति कारणेन तत्र. नुं सम्बन्धी नकारः इत्युक्ते किं लिङ्गं सूचयति? तत्र कः लिङ्गः? नपुंसकलिङ्ग. सम्बन्धी नकारः कः लिङ्गः, तो इट् इस् पुल्लिङ्गम् अस्ति. ओ, कः लिङ्गः? अस्तु. किं लिङ्गं? सो नपुंसकलिङ्गमेव. तत्र नुं सम्बन्धी नकारः केवलं नपुंसकलिङ्गविषये एव. तत्र प्रथमा द्वितीया बहुवचने तस्मिन् विषये एव एतत् एषः भागः सूचयति. अतः नुं सम्बन्धी नकारः
नपुंसकलिङ्गम् नुम् सम्बन्धी नकारः इत्युक्ते किम् इति पुनरेकवारम् एक्स्प्लेन् कर्तुं शक्नोति वा? विवरणं दातुं शक्नोति वा? विवरणं दातुं शक्नोषि वा? नुम् सम्बन्धी नकारः तत्र नपुंसकलिङ्गे किमपि पदं स्वीकुर्वन्तु, पुल्लिङ्गं वा स्त्रीलिङ्गं वा नपुंसकलिङ्गं वा, तत्र किं भवति, आदौ प्रातिपदिकं भवति, तदनन्तरं सुप्रत्ययः योजनीयं, सुप्रत्ययं योजनीयम्। अत्र नपुंसकलिङ्गस्य सुप्रत्यये एव नकारः आगच्छति। उदाहरणार्थं पुष्पम् इति स्वीकुर्मः चेत्, केवलम् अहम् एकमेव पदं स्वीकरोमि, समस्तपदं न, पुष्पम् इति स्वीकुर्मः चेत् तत्र किं भवति, पुष्प इति प्रातिपदिकं, किन्तु रूपं किं सिद्ध्यति, पुष्पं, पुष्पे, पुष्पाणि। तत्र णि श्रूयते किल, नपुंसकलिङ्ग प्रथमा विभक्ति बहुवचने, तस्मिन् विषये एव। नुम् सम्बन्धी नकारः इत्युक्ते तत्र एकम् अपि सूत्रम् अस्ति। किं कः सुप्रत्ययः तत्र योजनीयं, नपुंसकलिङ्ग जलज इति सूत्रम् अस्ति तत्र। अहं तत्र पूर्वस्मिन् वर्गे दर्शितवती इति चिन्तयामि, नो चेत् इदानीमेव अस्ति किल, एकनिमिषम्। नपुंसक अत्र पश्यतु, नपुंसकस्य झलचः इति अस्ति एकं सूत्रं, नपुंसकस्य झलचः इति सूत्रम् एव सुप्रत्यये नकारस्य आगमनकार्यं करोति। सो नकारस्य आगमः भवति, कुत्र भवति, सुप्रत्यये भवति। कस्य सुप्रत्यये भवति, नपुंसकलिङ्गस्य सुप्रत्यये भवति। अतः नुम् सम्बन्ध इति विषयः केवलं नपुंसकलिङ्गस्य तत्र सुप्रत्यये नकारस्य आगमः भवति इति सूचयति। अतः नुम् सम्बन्ध नकारः इत्युक्ते केवलं नपुंसकलिङ्गस्य प्रथमा विभक्ति द्वितीया विभक्ति बहुवचने। स्पष्टं वा? अस्तु। प्रयोगेण, प्रा प्लस् योगेण। सो पूर्वपदे रेपः अस्ति, निमित्तवर्णः अस्ति, यकारः अस्ति, अव्यवधायिकवर्णः, कवर्गस्य गकारः अपि अस्ति, अतः नित्यं नत्वं भवति। नित्यं नत्वं भवति कुमति च इति सूत्रेण। किन्तु तस्मात् पूर्वं तत्र प्रातिपदिकान्त नुम् विभक्तिषु च इति सूत्रमपि अस्ति। तत्र केन भागेन तत्र योगेण इति भवति, प्रातिपदिकान्त नकारः वा, नो चेत् नुम् सम्बन्धः वा, नो चेत् विभक्तिषु वा। I think it is विभक्तिषु। विभक्तिषु एव। तृतीया विभक्ति एकवचने रूपम् अस्ति चेत्, नो चेत् षष्ठी बहुवचने रूपम् अस्ति चेत् विभक्तिषु एव। तदनन्तरं कुमति च इति सूत्रेण नत्वं नित्यं भवति। अस्तु, विभूति महोदय एकनिमिषम्। वारी वाहनां, पूर्वपद वारी, उत्तरपद वाहनां,
पूर्वपदे रेप् अस्ति निमित्त वर्णम् उत्तरपदे वकार हकार अव्यवधायक वर्णम् ह व ह द्वय हवाई कप ये वैकल्पिक सूत्रेण अणत्वं भवति। सत्यं क वैकल्पिक क वर्ग नास्ति, क वर्ग वर्ण नास्ति। तत्र केन भागेन भवति? प्रातिपदिकान्तः वा नुं वा नो चेत् विभक्ति वा? विभक्ति विभक्ति षष्ठी विभक्ति अस्ति तत्र षष्ठी बहुवचनम् अतः विभक्ति सम्बन्धी नकारः। तदनन्तरं कुमति च सूत्रस्य अवकाशः एव नास्ति, अतः रूपद्वयं विकल्पेन भवति। धन्यवादः। धन्यवादः, सम्यक्। अहं मूढमति। न महोदय, न न न न अहं न श्रुतवती। किम् उक्तवान्? अहं न श्रुतवती। सः उक्तवान् मूढमतिः। न महोदय, तादृशं नास्ति, कोऽपि तादृशं नास्ति। This is the second time I'm listening, so I'm a little familiar. Swargagaminau. Tatra Swarga iti purvapadam, Gaminau iti uttarapadam. Repaha purvapade asti, so nimitta varnaha. Then madhye कुमति च इति सूत्रेण खवर्गीय खवर्गीय वर्णः अस्ति, नो अव्ययदायकवर्णः, ततः अण्णत्वं नित्यं भवति। तत्र णत्वं विभक्ति कारणात् अस्ति। द्वितीयवचने द्विवचन तत्र द्विवचनं भवति। सो तत्र न गामिन् शब्दः गामिणौ इति द्विवचन अस्ति। प्रथमाविभक्ति द्वितीयविभक्ति अपि समानरूपमेव। मासवापिन् तत्र प्रातिपदिके एव नकारः अस्ति, तादृशं तत्र स्वर्गगामिन्। That itself is enough. Okay. Yeah, okay. So whatever is applicable first, we should just take. Okay, astu. Mahodaya, I have to go help with the kids. धन्यवादः महोदय। क्षम्यताम्। मधुमती महोदय, भवती वदति वा?
Mother. So this is done. Swargavagino is Swargagamino is done. Swargagaminau. So she just finished with Swarga. Chakravakena. Chakra plus Vakena. Purvapade repah asti. Avyavadaika varnaha api santi. कवर्गः अस्ति उत्तरपदे अतः नत्वं नित्यं भवति मधुमति महोदये महोदय क्षम्यतां वदति वा इदानीं चक्रवाकेन तत्र पूर्वपदे रेपः अस्ति उत्तरपदम् इस् वाकेन and अव्यवदायिकवर्णाः सन्ति उत्तरपदे कवर्गस्य ककारः अस्ति अतः नत्वं नित्यं भवति अस्तु केन भागेन भवति तत्र प्रातिपदिकान्त नकारः इति अस्ति तदनन्तरं नुं सम्बन्धः विभक्ति conveniently I moved ahead and you caught me there can you go to that slide Vakena will be Tritiya ekavachana Vibhakti Rupa Sambandha विभक्ति सम्बन्ध नकारः एव तत्र अस्ति ओके सम्यक् धन्यवादः किमर्थं सर्वम् आगच्छति इति जना न जानामि अस्तु अहं मूढमति अतः न महोदय कृपया तादृशं मा वदतु सर्वं दृश्यति न मम दोषः तत्र अस्ति स्लैड् मध्ये अहं न जानामि किमर्थं तादृशम् अभवत् इति अस्तु अनन्तरम् अहं परिष्करोमि प्रभावेण अपि तादृशमेव किल तत्र पूर्वपदे निमित्तवर्णः रेपः अस्ति भावेण तत्र अव्यवधायकवर्णाः अतः नत्वं भवति तत्र क वर्गस्य वर्णः नास्ति अतः तृतीया विभक्ति नहीं तृतीया विभक्ति एकवचन वैकल्पिकः अतः रूपद्वयं भवति विभक्ति सम्बन्धी नकारः is like prayogena सम्यक् प्रयोगेण
अस्तु इदानीम् एकं नूतनसूत्रम् अद्य पश्यामः सकण्डपदे सकण्डे पदे समासे असमासे इदानीमपि वयं दृष्टवन्तः समासस्य विषये एव किन्तु सकण्डे पदे इत्युक्ते वयं सर्वदा चिन्तयामः समस्तपदं केवलं समस्तपदम् इत्येव अस्ति तत्र इति तादृशं न तत्र सकण्डपदम् इत्युक्ते तत्र संयुक्तपदमपि अस्ति समस्तपदमपि अस्ति कुत्र भेदः संयुक्तपदम् इत्युक्ते किं समस्तपदम् इत्युक्ते किम् इति पश्यामः सकण्डं पदं नाम समस्तपदं समस्तं पदं संयुक्तपदम् इति वा सकण्डपदम् इत्युक्ते सामान्यतया चिन्तनं कथमस्ति चेत् केवलं समस्तपदम् एव सकण्डपदम् इति वयं चिन्तयामः किन्तु तादृशं नास्ति अत्र सकण्डपदम् इत्युक्ते समस्तपदमिति भवति संयुक्तपदमपि भवति समस्तपदम् इत्युक्ते किम् अत्र सुबन्तपदम् अस्ति चेत् तस्य मेलनं भवति अतः सुबन्तम् एकं पदम् अस्ति द्वितीयपदमपि सुबन्तम् अस्ति चेत् तत्र एव समासः भवति उदाहरणं पश्यामः चेत् तत्र प्रा इति उपसर्गः अस्ति तदनन्तरं नयनम् इति अस्ति सर्वदा उपसर्गः अपि एकं पदमेव सुबन्तं पदम् अतः प्रा इति सुबन्तं नयनम् इति कृदन्तं कृत् प्रत्ययः योजयित्वा भवति यथा तवतु तत्र सर्वत्र सुप्रत्ययः योजयित्वा एव प्रथम सिद्ध्यति किल पठितवत् तत्र तवतु प्रत्ययः सुप्रत्ययः योजयित्वा एव पठितवान् इति भवति तादृशमेव तत्रापि नि इति धातुः भवति तदनन्तरं कृत् प्रत्ययः योजनीयं तदनन्तरं पुनः सुप्रत्ययः योजयित्वा एव नयनम् इति सिद्ध्यति वयं पश्यामः चिन्ता मास्तु इदानीं जानन्तु प्रा इत्यपि सुबन्तम् एव नयनम् इति पदमपि सुबन्तम् एव द्वयमपि सुबन्तम् अतः समस्तपदं प्रणयनम् इति भवति तत्र नत्वं भवति मधुमती महोदय भवती पठति वा आं महोदय सकण्डं पदं नाम समस्तं पदं संयुक्तपदम् इति वा समस्तं पदं समासः सुबन्तम् अधिकं सुबन्तं प्रा प्लस नयनं प्रणयनं समासे पूर्वपदे उपसर्गे निमित्तं भवति उत्तरपदे नत्वस्य कार्यं भवति समासे पूर्वपदे उपसर्गे निमित्तं भवति उत्तरपदे नत्वस्य कार्यं भवति पूर्वमपि वयं दृष्टवन्तः किल पूर्वपदे एव निमित्तवर्णः भवति किन्तु तत्र पूर्वपदे इत्युक्ते किम् उपसर्गः एव तत्र पूर्वपदं भवति तत्र निमित्तवर्णः अस्ति वा इति द्रष्टव्यम् अस्ति निमित्तवर्णः प्रा तत्र रेपः अस्ति तदनन्तरं नत्वस्य कार्यं सर्वदा समासपदे उत्तरपदे एव भवति तत्र नयनम् एव उत्तरपदं तत्र एव नत्वं भवति अतः प्रनयनम् इति भवति विभूति महोदय भवान् पठति वा असमस्तं पदम् असमासः संयुक्तपदं सुबन्तं प्लस तिङन्तं प्लस नमति प्रणमति संयुक्तपदे केवलं पदस्य संयोजनं भवति न तु समासः अत्र उपसर्गे निमित्तं भवति क्रियापदे णत्वस्य कार्यं भवति समासः सुबन्तानां भवति न तु तिङन्तानां धन्यवादः अतः तत्र समासे असमासे इति अस्ति समासे इत्युक्ते
सुबन्तानां भवति असमासे इत्युक्ते तत्र सुबन्तम् एकं पदम् अन्यत् पदं तिङन्तं सुबन्तं तत्रापि उपसर्गः एव भवति प्र इति तदनन्तरं तिङन्तम् इत्युक्ते किमपि लकाररूपं लट् लकाररूपं नमति इति अस्ति तत्रापि निमित्तवर्णः भवति वा इति पूर्वपदे पश्यतु रेपः अस्ति नत्वस्य कार्यम् उत्तरपदे भवति अतः नमति नत्वं तत्र भवति अतः समासः इत्युक्ते किं सुबन्तं द्वयमपि सुबन्तं भवति चेदेव तत्र समासः भवति किन्तु तत्र किम् अस्ति द्वयमपि सुबन्तं नास्ति प्रा इति सुबन्तम् एव किन्तु नमति इति तिङन्तं पदम् अतः तत्र समासः नास्ति केवलं संयोगः भवति संयोगः संयुक्तपदम् इत्युक्ते जस्ट् जायिनिङ्ग् आफ् द वर्ड्स् तत्र एव भेदः अतः समस्तपदम् इत्युक्ते प्रणयनं संयुक्तपदम् इत्युक्ते प्रणमति द्वयमपि सकण्डः एव अतः सकण्डं पदम् इत्युक्ते समस्तपदमपि भवति यथा प्रणयनम् इति समस्तपदं तदपि सकण्डपदम् एव तदनन्तरं संयुक्तपदम् इत्युक्ते प्रणमति तदपि सकण्डं पदम् एव इदानीं किमपि संशयः अस्ति वा एतावता स्पष्टं वा क्लियर् महोदय अहं समासं न जानामि समासम् इत्युक्ते सुबन्तस्य मेलनं पदद्वयं वा त्रयं वा any subanta any number of subantas can be joined together for samasa but for example we are taking only just two words subantam you can have either like 4 words or 5 words or 6 words 10 words समस्तपदम् so तत्र मेलनं भवति so संयुक्तपदं सकण्डं पदं नाम संयुक्तपदं समस्तपदम् इति वा इति राइट प्राणमति इदानीं वयं दृष्टवन्तः संयुक्तपदम् इति समस्तपदम् इत्युक्ते प्रणयनम् धातुभ्यः विद्यमानाः प्रत्ययाः द्विविधाः भवति अत्र धातुः अस्ति चेत् तिङ् प्रत्ययः योजयित्वा संयुक्तपदं भवति तदनन्तरं कृत् प्रत्ययः योजयित्वा आदौ प्रातिपदिकं सिद्ध्यति तदनन्तरं सुप्रत्ययः योजयित्वा एव सुबन्तं भवति अत्र पश्यतु असमासे आदौ प्राणमति इति भवति समासे इत्युक्ते प्रणयनम् तत्र किं भवति उपसर्गः धातुः शप् तिङ् प्रत्ययः समासे उपसर्गः धातुः कृत् प्रत्ययः तदनन्तरं सुप्रत्ययः प्र इति उपसर्गः धातुः नम् इति भवति अकारः शप् प्रत्ययः विकरणप्रत्ययः तिङ् प्रत्ययः ति अत्र किं भवति प्राणायनम् इति कथं सिद्ध्यति आदौ उपसर्गः तदनन्तरं धातुः नी धातुः तदनन्तरं कृत् प्रत्ययः योजनीयम् अन इति एकः कृत् प्रत्ययः अस्ति यथा तवतु तत्र तवत् इति कृत् प्रत्ययः भवति तादृशं तत्र ल्युट् इति एकः कृदन्तम् अस्ति तत्र कृत् प्रत्ययः अन ल्युट् इति एकः कृदन्तं तत्र अन इति कृत् प्रत्ययः ओके for tavatu you know right tavatu ta tavyat aniyat these are all a type of krit pratyaya krudanta like that there is one called lyut that is also called lyut so for tavatu pratyaya tavatu we have tavat as a
krit pratyaya. For kta, we have kta as a krit pratyaya. And for tavyat, we have tavya as a krit pratyaya. For aniyar, we have aniya as a krit pratyaya. Like that, for lut, you have ana as a krit pratyaya. Ataha, so krit pratyaya api yojaniyam, tadanantaram supratyaya api yojaniyam. Tadanantaram eva siddhyati. So you have to remember this thing. Dhatuhu yogaha krit pratyaya ado pratipadikam eva siddhyati. Then you add the krit pratyaya, you get nayana as a rupam. So first you get, by adding krit pratyaya, only the pratipadikam. Pratipadikam. Yes, only you get the pratipadikam there. So nayana is a pratipadikam. Nayana is a pratipadikam. Then you have to again add the supratyaya. Atra asti kila am iti supratyaya. Only when you add that supratyaya, you get the complete form nayanam. Then you add upasarga, it becomes pranayanam. So dhatu plus ting is tinganta shabda. Dhatu plus krit is pratipadikam. Pratipadikam plus it's subantam. It's subantam. Satyam. Because we, by mistake, we always think once we add krit pratyaya, we get the subanta pada. No, first we get the pratipadikam only by adding the krit pratyaya. Then by adding the supratyaya only, you get the subantam. So remember that one. Okay. Ataha etad vadatu. Sorry. Pratipadika pada can be derived from dhatu and without dhatu also. Yeah. Or it is always derived from dhatu only. No, pratipadika without dhatu. For example, for shabda vibhakti rupani tatra santi kila. Rama shabdavat, Nadi shabdavat. There and all you don't have dhatu there, right? Only Rama. So, but Rama also must have been derived from some dhatu, or no? Rama. I'll one time I'll check and let you know, Mahodaya. Possibility is there, but let me double check it and come back to you. Okay. So dhatuhu yogaha krit pratyaya ado pratipadikam siddhyati tadanantaram lyut pratyayah krit pratyayah ityukte tatra lyut eva suchayati ana iti lyut pratyayah. So nayana tadapi ekam pratipadikam eva. Nayana is a pratipadikam. Tadanantaram am iti supratyayah yojayitva eva pranayanam iti bhavati. अतः सुबन्तं योगः तिङन्तं असमासे. किमर्थम् असमासे? तत्र द्वयमपि सुबन्तं नास्ति, एकमेव सुबन्तम् अस्ति, अनन्तरं तिङन्तमेव अस्ति. किन्तु समासे द्वयमपि सुबन्तं भवति. अतः तत्र एव भेदः. सो सुबन्तं योगः तिङन्तं संयुक्तपदम् इति उच्यते. सुबन्तं योगः सुबन्तं समस्तपदम् इति उच्यते. अवगच्छति वा? Very clear. अतः सकण्डपदम् इत्युक्ते तत्र संयुक्तपदं सूचयति वा, नो चेत् समस्तपदं सूचयति वा, किं सूचयति इति द्रष्टव्यम्. अत्र द्वयमपि सुबन्तम् अस्ति चेत् समस्तपदम्, एकं सुबन्तं पदम् एकं तिङन्तम् इति अस्ति चेत् संयुक्तपदम्. And in this context, for this the upcoming sutra, tatra subantam ityukte upasargah eva tatra bhavati. Okay, so upasargah is a padam, it is a subantam padam. So sanyukta padam iti in this context we will be referring only to subantam as the upasarga. The upasarga is only
subantam padam there. Then tinantam can be any lakara rupam. Okay. तत्र किमपि संशयः अस्ति चेत् पृच्छन्तु. एतावता स्पष्टं वा? आं महोदय. अस्तु. भवती पठति वा? आं महोदय. नत्वं समासे असमासे उपसर्गात् उपसर्गाद समासेपि नोपदेशस्य उपसर्गात् असमासेपि नोपदेशस्य अस्य सूत्रस्य अर्थः उपसर्गस्थात् निमित्तात् परस्य नोपदेशस्य धातोः नस्य नः स्यात् समासे असमासे अपि. उपसर्गस्थात् अत्र एतादृशम् अत्र उपसर्गात् असमासे अपि नोपदेशस्य. अत्र असमासे अपि, अत्र अपि इत्युक्ते समासे अपि भवति, असमासे अपि भवति, असमासे अपि भवति. तादृशम् अस्माभिः अवगन्तव्यम्. अतः उपसर्गात् असमासे अपि इत्युक्ते अत्र समासे सामान्यतया भवति, किन्तु असमासे अपि णत्वं भवति, तादृशं सूचयति. So we have to clearly understand, normally in samasa the natvam does not happen, but because of this sutra natvam happens in samasa also. But here they are going one step further. Asamase api ityukte atra asamase ityukte kim suchayati ityukte संयुक्त पदे अपि भवति इति सूचयति. So आसमासे इत्युक्ते संयुक्तपदं, समासे इत्युक्ते सुबन्त समासपदं, समस्तपदम्. ओके, पठति वा? उपसर्गाः. Upasarga. I didn't understand the first. I mean the sutrasya arthaha. We will go step by step, Mahodaye. Okay. So first we will find out about nopadeshasya विषये इदानीं चिन्ता मास्तु. केवलं वयं पश्यामः उपसर्गस्य विषये आदौ. महोदय. उपसर्गाः 22 उपसर्गाः सन्ति. प्र, परा, अप, सम, अनु, अव, निस्, निर्, दुस्, दुर्, वि, आ, आङ्, नि, अधि, अपि, अति, सु, उत्, अभि, प्रति, परि, उप, 22. Okay, so 22. Nimitta varneshu, typically it is ra, sha, r, kevalam, repaha, pancha upasargeshu asti. So out of this 22, in only 5 repaha asti. So out of अत्र निमित्तवर्णाः 4 सन्ति, किन्तु तत्रापि केवलं रेपः एव भवति उपसर्गे. तदपि सर्वेषु उपसर्गेषु न, केवलं 5 उपसर्गेषु एव भवति. 5 उपसर्गाः प्र, परा, निर्, दुर्, परि. तत्र प्रति इत्यपि अस्ति, किन्तु तत्र किमर्थं न भवति? अत्र रेपः तत्रापि अस्ति, प्रति इत्यपि उपसर्गे अपि अस्ति. रेपः अन्तिमे नास्ति खलु?
न तादृशं न अत्र कः वर्णः अस्ति तकारः अस्ति तकारः अस्ति इकारः अस्ति इकारः अव्यवदायकवर्णः किन्तु तकारः व्यवदायकवर्णः अतः एव that is why it is not included here so you have to see अत्र निमित्तवर्णः अस्ति वा इति पश्यन्तु निमित्तवर्णात् अनन्तरमपि कः वर्णः अस्ति अत्र परा इति अस्ति रेपः अस्ति अनन्तरम् आकारः अपि अस्ति किन्तु आकारः अव्यवदायकवर्णः स्वरः अतः परा अपि तत्र भवति किन्तु प्रति तत्र तकारः व्यवदायकवर्णः अतः एव न भवति तत्रापि पश्यतु परि रेपः अस्ति तदनन्तरम् इकारः अस्ति इकारः अपि अव्यवदायकवर्णः स्वरः अतः एव अतः 5 उपसर्गाः एव भवितुम् अर्हन्ति out of 22 upasargas only 5 upasargas are qualified to be used in this natva karya the sanyukta pada अस्तु वयम् इदानीमेव स्थगयामः वा we will continue this part in the next class प्रार्थना श्लोकम् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्युर्मा अमृतं गमय ॐ शान्ति शान्ति शान्तिः श्री गुरुभ्यो नमः हरिः ओम् धन्यवादः महोदय धन्यवादः शुभरात्रि शुभरात्रि